श्रीगणेशाय नमः। अथ श्री सूर्यकवच स्तोत्रम्। याज्ञवल्क्य उवाच। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतत् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिन्मणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्री सूर्यार्पणमस्तु। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतत् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिन्मणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्री सूर्यार्पणमस्तु। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतत् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिन्मणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके। दधाति यः करे तस्य वशगाः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्रीसूर्यार्पणमस्तु। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतत् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः। नेत्रे दिन्मणिः पातु श्रवणे वासरेश्वरः। घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्रीसूर्यार्पणमस्तु। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतत् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः। नेत्रे दिन्मणिः पातु श्रवणे वासरेश्वरः। घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्रीसूर्यार्पणमस्तु। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतत् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः। नेत्रे दिन्मणिः पातु श्रवणे वासरेश्वरः। घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः। शुष्णातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्रीसूर्यार्पणमस्तु। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतत् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः। नेत्रे दिन्मणिः पातु श्रवणे वासरेश्वरः। घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः। शुष्णातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्रीसूर्यार्पणमस्तु। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतत् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः। नेत्रे दिन्मणिः पातु श्रवणे वासरेश्वरः। घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः। शुष्णातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्रीसूर्यार्पणमस्तु। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतत् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः। नेत्रे दिन्मणिः पातु श्रवणे वासरेश्वरः। घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्रीसूर्यार्पणमस्तु। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतत् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः। नेत्रे दिन्मणिः पातु श्रवणे वासरेश्वरः। घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्रीसूर्यार्पणमस्तु। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतत् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः। नेत्रे दिन्मणिः पातु श्रवणे वासरेश्वरः। घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्रीसूर्यार्पणमस्तु। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतत् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः। नेत्रे दिन्मणिः पातु श्रवणे वासरेश्वरः। घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्रीसूर्यार्पणमस्तु। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतत् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः। नेत्रे दिन्मणिः पातु श्रवणे वासरेश्वरः। घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्रीसूर्यार्पणमस्तु। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतत् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः। नेत्रे दिन्मणिः पातु श्रवणे वासरेश्वरः। घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्रीसूर्यार्पणमस्तु। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतत् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः। नेत्रे दिन्मणिः पातु श्रवणे वासरेश्वरः। घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्रीसूर्यार्पणमस्तु। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलां ध्यात्वा सहस्रकिरणं स्तोत्रमेतत् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः। नेत्रे दिन्मणिः पातु श्रवणे वासरेश्वरः। घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्रीसूर्यार्पणमस्तु। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलां ध्यात्वा सहस्रकिरणं स्तोत्रमेतत् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः। नेत्रे दिन्मणिः पातु श्रवणे वासरेश्वरः। घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्रीसूर्यार्पणमस्तु। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलां ध्यात्वा सहस्रकिरणं स्तोत्रमेतत् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः। नेत्रे दिन्मणिः पातु श्रवणे वासरेश्वरः। घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः। शुष्णातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्रीसूर्यार्पणमस्तु। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकां देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलां ध्यात्वा सहस्रकिरणं स्तोत्रमेतत् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः। नेत्रे दिन्मणिः पातु श्रवणे वासरेश्वरः। घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः। शुष्णातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्रीसूर्यार्पणमस्तु। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकां देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलां ध्यात्वा सहस्रकिरणं स्तोत्रमेतत् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः। नेत्रे दिन्मणिः पातु श्रवणे वासरेश्वरः। घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः। शुष्णातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्रीसूर्यार्पणमस्तु। शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभां शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकां। देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलां ध्यात्वा सहस्रकिरणं स्तोत्रमेतत् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिन्मणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः। शुष्णातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। श्री सूर्यार्पणमस्तु।